व्याख्या मुद्रां करसरसिजैः पुस्तकं शङ्खचक्रे बिभ्रद्भिन्नस्फटिकरुचिरे पुण्डरीके निषण्णः अम्लानः श्रीरमृतविशदैरंशभिः प्लावयन्माम् आविर्भूयाद्दनघमहिमा मानसे वागधीशः। कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। संस्कृतशौर्यम् इति आमुखपटले सम्बद्धाः समेऽपि विद्वांसः समेऽपि जिज्ञासवः छात्राः सहृदयाः सज्जनाः एतस्य संस्कृतशौर्यमिति आमुखपटलस्य संस्थापकः प्रबन्धकश्च डॉक्टर राजकुमारः समेषां स्वागतं वर्धते तस्मिन् महाभाष्यव्याख्याने। अन्याः साम्प्रतं महाभाष्यस्य तृतीयाध्यायस्य द्वितीयपादस्य व्याख्यानं चलति। तत्रादौ भाषायां सदादिभ्यो वा लिट् नारायण भाषायां सदवसश्रुवः इति सूत्र विषये विचारः भवति। तावत् पूर्वं काशिका ग्रन्थे तस्मिन् सूत्रे कीदृशः विचारः तदुच्यते। काशिकाकारः यत्र कथयति यत् सदवसश्रु इत्येतेभ्यः धातुभ्यः परस्य लिटः भाषायां विषये विकल्पेन क्वसुः इत्यादेशो भवति। अत्र आदेश विधानादेव लिंगपि लिडपि तद विषयः अनुमीयते यतोहि तत् स्थानिकत्वात्। अत्र स्थानिकभावात् तत् लिट्त्वं तत्र वर्तते, अतः तत्र द्वित्वादिकार्यं भवति। अत्र प्रयोगः वर्तते उपसेदिवान् कौत्सः पाणिनिम् इति प्रयोगः वर्तते। अत्र षड्रि धातुः वर्तते, तेन द्वित्वादिकार्ये कृते यत्त्वाभ्यासलोपे सति स्वादिकार्ये सति उपसेदिवान् इति रूपं भवति। तेन मुक्ते यथा प्राप्तं प्रत्ययः भवन्ति उपासदत् उपासीदत् उपससाद। तेन मुक्ते अर्थात् यदा कुसु प्रत्ययः न भवति तदा अत्र भूतकाले ये प्राप्ताः प्रत्ययाः सामान्यतया यथा अद्यतन भूत इति विषये उपासदत् इति नारायण अत्र उपासदत् इति लुङ्लकारे उपासीदत् इति लङ्लकारे उपससाद इति लिट्लकारे रूपं भवति। अनुशिवान् कौत्सः पाणिनिम् अत्र वसधातोः एतत् रूपं वर्तते। अन्ववात्सीत् अन्ववसत् अनुवास एवं रूपेण अत्रापि अन्ववासीत् इति रूपं वर्तते लुङ्लकारस्य, अन्ववसत् इति लङ्लकारस्य, अनुवास इति लिट्लकारस्य रूपं वर्तते। एवं श्रुधातोः उपशुश्रुवान् कौत्सः पाणिनिम् उपाश्रौषीत् उपाशृणोत् उपशुस्राव। उपाश्रौषीत् इति लुङ्लकारस्य, उपाशृणोत् इति लङ्लकार तत्र लङ्लकारस्य, उपशुस्राव इति लिट्लकारस्य रूपं भवति। एवं लुङ् लङ् विषये परत्वात् अनुवृत्तेः क्वसुर् भवति। लुङ् लङ् विषयेऽपि परस्तात् अनुवृत्तेः क्वसु प्रत्ययस्यापि स्वरूपं भवति इति एवं रूपेण काशिका ग्रन्थे प्रतिपादितं वर्तते। अद्य भाष्यकारः एतस्मिन् सूत्रे कथं भूतं विचारं प्रस्तौति तावत् उच्यते। तत्पूर्वं वार्तिकमस्ति। भाषायां सदादिभ्यो वा लिट् अर्थात् छन्दसि तु नित्यं लिट् भवति, तत्र क्वशु प्रत्ययः भवति, लिट्लकारो भवत्येव। भाषायां सदादिभ्यो वा विकल्पे लिट् भवति, अन्यथा तत्र क्वशु प्रत्ययान्तः एतेषु तत्र धातवः प्रयुज्यन्ते। भाषायां सदादिभ्यो वा लिट् वक्तव्यः। किं प्रयोजनं? तत्र प्रयोजन विषये प्रश्नः भाष्यकारस्य वर्तते। तदुत्तरमपि तत्र तत्पूर्वं वार्तिककारः प्रस्तौति। तद्विषये लुङः अनिवृत्त्यर्थं तस्य विषये नाम तस्य लिटः विषये लुङः अनिवृत्तिर् यथा स्यात् अर्थात् लुङ्लकारोऽपि स्यात्। यदा लिट् न भवति तदा पक्षे तत्र लुङ्लकारोऽपि स्यात्। उपसेदिवान् कौत्सः पाणिनिम् उपासदत् इति रूपद्वयं तत्र प्रयुक्तम् अस्ति।
एवं उच्यते न केवलं लुङ्लकारः एव भवतु अपितु अनद्यतन लट्लकारोपि लङ्लकारोपि भवतु अनद्यतन भूतानद्यतन पक्षे तत्र परोक्षे तत्र लिट्लकारोपि भवतु अनद्यतन परोक्षयोश्च अनद्यतन परोक्षयोश्च वा लिड् वक्तव्यः उपसेदिवान् कौत्सः पाणिनिम् उपासीदत् उपासदा तत्र कोत्सु प्रतिरेष्यते उपसेदिवान् इति अत्र लङ्लकारे उपासीदत् इति लुङ्लकारे च एवमेवं तत्र क्षम्यतां तत्र उपासदत् इति लुङ्लकारस्य रूपं पूर्वं प्रदत्तं वर्तते तद्विषये लुङः निवृत्त्यर्थम् अत्र कोषु प्रत्ययान्तः उपसेदिवान् कौत्सः पाणिनिम् इति प्रयोगः उपासीदत् इति लङ्लकारस्य प्रयोगः उपससाद इति लिट् लकारस्य प्रयोगः वर्तते एवम् अस्ति एतस्य विषयः अग्रे तत्र वार्तिककारः कथयति अपवाद प्रतिषेधाद्धि तयोर्भावः अपवाद प्रतिषेधात् अपवादस्य प्रतिषेधात् तत्र हि तयोर्भावः नाम लुङ् तत्र लङ्लिटोः भावः अर्थात तत्र तौ लङ्लिटौ स्याताम् अतएव अत्र उच्यते कौ तौ लङ्लिटौ इति भाष्यकारः एतस्य व्याख्यान विषये वदति अत्र एतस्मिन् विषये कैयट् ग्रन्थोऽपि अवलोकनीयः वर्तते कैयटः एतस्य विषये किं कथयति कैयटः कृते लुङ्गः अपवादः एतत् सूत्रानुमितः लिट् यतो हि लुङ्लकारस्य प्रयोगः सामान्यभूते भवति तत् सामान्यभूतत्वात् तत्र अद्यतनभूतेऽपि तस्य प्राप्तिः परोक्षान्यद्यतनभूतेऽपि तस्य प्राप्तिः सामान्यभूते तु प्राप्तिरस्त्येव फलतः लुङ्लकारं तत्र प्रवाद्यैव तत्र लङ्लकारस्य प्रवृत्तिर्भवति अथ च लिट्लकारस्य प्रवृत्तिर्भवति अतएव अत्र उच्यते लुङ्गः अपवादः एतत् सूत्रानुमितः लिट् अति भवति अनेन सूत्रेण तत्र अनद्यतने लङ् परोक्षे लिट् इति सिद्ध्यति तत्र अपवादत्वात् एवं तत्र अस्य लिटः लङ् लिटोश्च प्रतिषेधे तत्र अस्य लिटः लङ् लिटोश्च प्रतिषेधे परत्वात् लङ् लिटौ स्याताम् इत्यर्थः अस्य तु भूत सामान्यम् अवकाशः एतत् आदेश विधानानुमितस्य लिटः सदादिभ्यः कोसुः न तु परोक्षे लिट् इत्यनेन विहितस्य तस्य अप्रकृतत्वात् एवं तत्र कैयटः एतस्य भाष्यग्रन्थस्य व्याख्यानं कृतवान् अत्र वार्तिकम् अग्रे वर्तते तस्य कोसुः अपरोक्षे नित्यम् तस्य लिटः भाषायां कोसुः अपरोक्षे नित्यं भवति परोक्षे वैकल्पिकम् अथ च तत्र अपरोक्षे नित्यं भवति इति तात्पर्यं वर्तते एतस्य विषये अत्र कैयटः कथयति यत् नित्यग्रहणं वा इति प्रकृत्य विकल्पस्य निवृत्त्यर्थम् यतो हि पूर्वं वा इत्युक्तं वर्तते तत्र भाषायां सदादिभ्यो वा लिट् इति वार्तिके एवं अतएव अत्र वा इत्यस्य निवृत्तिं सूचयति अत्र भाष्यकारः यत् तस्य लिटः भाषायां कोसुरपोक्षे नित्यम् इति तस्य वा इत्यस्य निवृत्तिः कथं स्यात् तर्हि नित्यम् इति शब्दस्य प्रयोगे एव तस्य तत्र वा इत्यस्य निवृत्तिर्सूच्यते अतएव नित्यग्रहणं वा इति प्रकृतस्य विकल्पस्य निवृत्त्यर्थम् अपरोक्षग्रहणं परोक्षे लिट् इत्यनेन विहितस्य लिटः तिङां श्रवणार्थम् एवम् एतस्य व्याख्यानं तत्र कैयटेन विहितमस्ति अग्रे भाष्यकारः एतद् वार्तिकं विचारेण कथयति तस्य कोसु अपरोक्षे नित्यम् इत्यत्र यत् अपरोक्ष इति शब्दः अत्र गृहीतः वर्तते तस्य आवश्यकता नास्ति अपरोक्षग्रहणेन नार्थः
तस्य क्वसुः नित्यमेव, तस्य क्वसुः नित्यमेव भवति। तत्र अतएव तत्र अपरोक्ष इति ग्रहणस्य तात्पर्यं नास्ति। अन्यथा अपरोक्ष इत्युक्ते परोक्षे तत्र विकल्पेन भवति इति स्यात्। अतः अत्र अपरोक्ष इति ग्रहणस्य प्रयोजनं नास्ति। तस्य क्वसुः नित्यमेव। केन इदानीं लिटः परोक्षे श्रवणं भविष्यति? परोक्षे लिट् इत्यनेन लिटः श्रवणं भविष्यति। तत्तर्हि वक्तव्यम् उच्यते न वक्तव्यम्। अनुवृत्तिः करिष्यते। भाषायां सदादिभ्यो वा लिट् भवति, लिटश्च क्वशुर्भवति। एवं भाषायां सदादिभ्यो लिट् विकल्पेन भवति, लिटश्च क्वशुर्भवति। लिटः स्थाने क्वशु इति भवति। ततः लुङ् लुङ् भूते काले भवति। भाषायां सदादिभ्यो वा लिट् भवति, लिटः स्थाने क्वशुः भवति। अनन्तरं तत्र अनद्यतने लङ् इति सूत्रं वर्तते। अनद्यतन भूतकाले लङ् लकारस्य प्रयोगः भवति। तत्रापि भाषायां सदादिभ्यो वा लिट् भवति, लिटश्च क्वशुर्भवति। अनन्तरं परोक्षे लिट् इति सूत्रं जायते। परोक्षे लिट् भवति, भाषायां सदादिभ्यो वा लिट् भवति, लिटश्च क्वशुर्भवति इति भाष्यकारः आह एतस्य विषये। पुनश्च तत्र एतस्य विषये ज्ञातव्यं वर्तते। यतोहि परोक्षे लिट् इति सूत्रं भवन्तः जानन्ति एव। अद्यतन परोक्षे तत्र धातोः लिट् लकारस्य प्रयोगः भवति। अयं लिट् लकारः भाषायां सदादिभ्यो विकल्पेन भवति। अतः तत्र लिटः स्थाने क्वशुः भवति पक्षे। तस्यापि अत्र अयम् अर्थः अत्र भाष्यकारः प्रस्तौति। तस्य क्वशुरपरोक्षे नित्यम् एतेतन्न वक्तव्यं भवति। अर्थात् तत्र तस्य क्वशुः अपरोक्षे नित्यम् इति वार्तिकस्य आवश्यकता नास्ति इति वार्तिकम् अत्र प्रत्याख्याति भाष्यकारः। अत्र कैयटः अपि किञ्चित् विचारयति। कैयटस्य अपि विचारः अस्माभिः ज्ञातव्यो भवति। अनद्यतन परोक्षयोश्च वचनेन वा लिट् अयं विधीयते यत्र यस्मिन् पक्षे अयं लिट् न भवति तत्र लङ् लिटौ भवतः इति कैयटस्य कथनमस्ति। ततश्च अपरोक्षे लिट् इति विहितस्य लिटः अन्येन सूत्रेण विहितत्वात् तत्र क्व स्वभावात् तिङः भवन्ति इति विषये अत्र उच्यते वर्तते। अत्र भाषां सदैव लिट् इति विषये प्रस्तौति। लिटः कालज वा इत्यतः वा इत्यनुवर्तते। तच्च न क्वशुना सम्बध्यते किं तर्हि लिटः सम्बध्यते। अतः लिटः वैकल्पिकत्वम् अस्ति, क्वशु वैकल्पिकत्वं नास्ति। तत्र वा वचनात् पक्षे लुङ् अपि भवति। ततः अनद्यतने अत्र लङ् लकारः भवति, परोक्षे लिट् लकारः भवति इति सूत्रस्य अनुवर्तनात् अनद्यतन परोक्षयोरपि सदादिभ्यो वा लिट् भवति इति एव रूपेण व्याख्यानं कैयटेन कृतं। तात्पर्यम् इदमस्ति यत् भाषायां लिटः प्रयोगः वैकल्पिकः, क्वशुः प्रयोगः अत्र भवति। यतो वाय् ग्रहणात् पक्षे तावत् लुङ् लकारस्य लङ् लकारस्यापि प्रयोगः भवति, लिट् लकारस्य प्रयोगः अस्त्येव। एवं रूपेण सर्वत्र व्यवहारः एतस्य सञ्जातः। इत्थम् एतत्सूत्रं भाष्यकृता व्याख्यातं भवति। अग्रे तत्र सूत्रमस्ति उपेयी वा ननाश्वा ननु चानश्च इति सूत्रं किं कथयति किंच एतस्य तात्पर्यम् इति तावत् पूर्वं काशिका ग्रंथ दिशा विचार्यते। काशिकाकारः कथयति उपेयीवान् अनाश्वान् अनुचान् एते शब्दाः निपातनात् सिद्ध्यन्ति। अत्र उपेयीवान् इत्यस्य कथं सिद्धिः, अनाश्वान् इत्यस्य कथं सिद्धिः, अनुचान् इत्यस्य कथं सिद्धिः निपातनात् भवति। ततः अत्र काशिकाकारः सम्यक् प्रतिपादयति। सः कथयति उपपूर्वात् इण् धातोः क्वसु प्रत्यये कृते सति उपेयीवान् इति रूपं जायते। यथा अत्र इण् गतौ धातुः वर्तते उप इ क्वसु प्रत्यये कृते वस् इति भवति। उप इ वस् अनन्तरं द्युत्तकार्यं भवति। उप इ वस् अत्र तत्र लोपस्य किमपि स्वरूपं नास्ति। अतः उप इ वस् इति भवति। अत्र बलादि अर्धातुकम् आदाय अत्र इडागमोऽपि जायते। तेन उप इ वान् इति भवति। अत्र इणगतो धातुः इ वर्तते, सार्वधातुक अर्धातुकौ तस्य गुणः भवति, अयादेशो भवति। तेन
ईवान इति भवति उपि इति योगे सति गुणे कृते उपेयवान इति रूपं जायते। अत्र द्विवचनम् अभ्यास दीर्घत्वं तत्सामर्थ्यात् एकादेश प्रतिबन्धः तत्र वस्वेकाद्घसाम् इत्यनेन अनेकास्त्वात् इड न प्राप्नोति स निपात्यते। अत्र निपातनात् किं किं भवति तदुच्यते। पूर्वं दुर्वचनम् अभ्यास दीर्घत्वं, दुर्वचनम् अपि स्वतः भवति, अभ्यास दीर्घत्वम् अपि स्वतः भवति, यतोहि तत्तालितानि सूत्राणि प्रवर्तन्ते। तत्सामर्थ्यात् एकादेश प्रतिबन्धः, तत्सामर्थ्यात् एकादेश प्रतिबन्धः वर्तते। अत्र दीर्घ विधानम् अनर्थकम् एकादेशेन दीर्घसिद्धत्वात्, अतः अत्र दीर्घ विधान सामर्थ्यात् तत्र एकादेशः न भवति। तत्र वश्वेकाज् घसाम् इति अनेकस्त्वात् तत्र इण न प्राप्नोति, सो अत्र इणादेशः इडागमः निपात्यते। अभ्यासस्य श्रवणं धातुरूपस्य यणादेशः इति कृते सति अत्र उपेयवान् वर्तते। अत्र क्षम्यताम्, अत्र यणादेशः भवति, गुण इति न भवति, गुणस्य प्रतिबन्धः जायते, यतो क्वसु इत्यत्र कित् इति वर्तते। अतः अत्र उप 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 इ वस् इत्यवस्थायाम् अत्र यणि सति उपेयवान्, तत्र ईवान् इति भवति, उप इत्यत्र सवर्ण दीर्घे नारणे, अत्र आद्गुणः इति गुणे कृते सति उपेयवान् इति जायते। क्रादिनियमात् प्राप्तस्य वस्वेद्गताम् इति प्रतिषिद्धः स पुनः इट् प्रति प्रसूयते, तेन अजादौ न भवति उपेयुषः उपेयुषा इति अग्रे तत्र वर्तते। वसु इति प्रतिषिद्धः स पुनः इट् प्रति प्रसूयते, निपातात् प्रतिप्रसूयते। अर्थात् निषिद्धस्य प्राप्तस्य निषेधः, निषेधस्य पुनः प्राप्ति एव प्रतिप्रसवः इति भवति। एवं प्रतिप्रसूयते इति कथनं वर्तते। न च अत्र उपसर्गः तन्त्रम्, अत्र उपसर्गः तन्त्रं नास्ति। अन्योपसर्ग पूर्वात् निरुपसर्गाच्च भवत्येव। अर्थात् अत्र उप इति उपसर्गे सत्येव ईवान् इति रूपं निष्पद्यते, अन्यथा न निष्पद्यते इति बन्धः प्रतिबन्धः नास्ति इति तत्र तन्त्रं शास्त्रं तथा न कथयति। अन्य उपसर्गपूर्वकादपि तथा भवितुमर्हति, तत्र निरुपसर्गादपि भवितुमर्हति। समीवान् ईवान् इत्यपि प्रयोगः अत्र प्रयोगद्वयम् अत्र दत्तं वर्तते। वा वचनानुवृत्तेश्च पूर्ववत् लडादयोऽपि भवन्ति, लङादयोऽपि भवन्ति। यथा पूर्वम् अत्र भवति तथा लङादि कार्याणि अपि वर्तन्ते। तेन उपागात् उपैत् उपेयाय, अत्र उपागात् इति लुङ् लकारे, उपैत इति लङ् लकारे, उपेयाय इति लिट् लकारे प्रयोगः अत्र दत्तः वर्तते। एवं अत्र अश् भोजने इति धातुः वर्तते, तस्मात् अत्र न पूर्वः, अत्र अश् अतिशयेन श्नाति इति आश्वान् इति भवति। अत्र न समासः, तेन अनाश्वान् इति भवति। तो अनाश्वान् इत्यत्र लुङ् लकारे नाशीति इति, लङ् लकारे नाश्नाति इति, एवं तत्र लिट् लकारे नाशीति रूपं भवति। एवं अनुचान् इत्यत्रापि वच परिभाषणे इति धातुः, तस्मात् कर्तरि अत्र कानिच् प्रत्ययः, कानिच् प्रत्ययः तेन अनुचान् वदति। अत्र द्वित्वाधिकारे सति अत्र ऊचानः न समासे अनुचानः, अन्ववोचत् अन्वब्रवीत् अनुवाच, एतानि रूपाणि तत्र लुङ् लकारस्य लङ् लकारस्य लिट् लकारस्य दर्शितानि। तो इत्थं विचारः अत्र एतस्य सूत्रस्य काशिका ग्रन्थे वर्तते। पश्यामस्तावत् भाष्ये, भाष्ये कीदृशः विचारः अत्र आगतः। भाष्यकारः तत्र प्रथममेव प्रश्नं प्रस्तौति, किमर्थम् उपेयवान् इति निपातनं क्रियते। उपेयवान् इत्यस्य निपातनस्य आवश्यकता का वर्तते, किमर्थम् अत्र एतन्निपातनं विहितं वर्तते। तत्र एतस्मिन् विषये वार्तिककारः वार्तिकं प्रस्तौति, उपेयुष निपातनम् इडर्थम्। उपेयुष निपातनं क्रियते इडर्थम्, अर्थात् इडागम विधानार्थम्। अन्यथा तत्र इडागम इड् यथा स्यात्, इडागमस्य प्रयोग तत्र स्यात्,
अन्यथा इडागमः यतो हि उपेयो इडागमं विहाय सर्वमपि कार्यं स्वतः सिद्धं भवति तदर्थं निपातनस्य आवश्यकता न वर्तते इति भाष्यकारस्य इति धिया भाष्यकारस्य एवं भूतः प्रश्नः वर्तते। किन्तु तत्र कथयति सर्वं भवितुमर्हति किन्तु इडागमो न भवितुमर्हति। कथं न भवितुमर्हति? नैतदस्ति प्रयोजनं सिद्धः अत्र इट् वश्वेकाज्यात् घसाम् इति इडागमः सिद्ध्यति। तदा उच्यते द्विर्वचने कृते अनेकास्त्वात् न प्राप्नोति। यदि द्वित्वं स्यात् तर्हि अनेकास्त्वात् अत्र इडागमः न भवितुमर्हति। अत्र प्रश्नः भवति पूर्वम् इडागमः स्यात् अनन्तरं द्वित्वादिकार्यं स्यात् तर्हि तत् न दोषः कश्चन भवति। उच्यते अत्र विचारः भवति इदं सम्प्रदार्यं द्विर्वचनं क्रियताम् इडिति किमत्र कर्तव्यं परत्वात् इडागमः अर्थात् उभयोः प्राप्तिर्भवति। इडागमस्य प्राप्तिः भवति द्वित्वस्य प्राप्तिर्भवति। किन्तु परत्वात् अत्र किं जायते? अत्र तत्र द्विर्वचनं भवति। नित्यं तत्र द्विर्वचनं क्रियताम् इति किमत्र कर्तव्यं परत्वात् इडागमः परत्वात् इडागमस्य प्राप्तिः। यदा उच्यते एवं न नित्यं द्विर्वचनं कृतेपि इट् प्राप्नोति अकृते प्राप्नोति। अतः द्विर्वचनं तर्हि परत्वात् इडागमं प्रबाध्य परत्वात् यस्य इडागमस्य या प्राप्तिः वर्तते तम इडागम नित्यत्वात् प्रबाध्य अत द्विर्वचनं भविष्यति अनन्तरम् इडागमः प्राप्नोति। उच्यते इडपि नित्यः वर्तते कृतेपि द्विर्वचने एकादेशे च प्राप्नोति अकृते प्राप्नोति। तो यदा उभयोः नित्यता वर्तते तर्हि किं स्यात्? उच्यते न अत्र एकादेशः प्राप्नोति। किं कारणं? दीर्घ इणः कितीति इति दीर्घत्वेन बाध्यते। अत्र दीर्घ इणः कितीति इति रीत्या अत्र तस्य बाधनं जायते तेन दीर्घत्वेन बाध्यते। तदा एतद् उपेयुष निपातनम् इडर्थं क्रियते। तदेतत् उपेयुष इति निपातनम् इडर्थं क्रियते यत्र इडार्थं इडागमः तत्र स्यात्। अग्रे तत्र विचारः भवति यत् उपेयुष निपातनम् इडर्थम् इति चेत् अजादौ अतिप्रसंगः अर्थात् उपेयुष इति निपातनम् इडार्थम् इति भवान् वदति चेत् तर्हि अजादौ इटः अतिप्रसंगः भवति। अजाद् विषयेपि तत्र इडागमः स्यात्। उपेयुषा उपेयुषे उपेयुषः उपेयुषि अर्थात् टा विभक्ते ङे विभक्तौ ङसि ङसौ विभक्त्योः एवं उपेयुषिति सप्तम्यन्त ङि इति परे अत्रापि स्यात्। तर्हि एतेषां समेषां स्वरूपाणां वारणं कथं भवितुमर्हति इति धिया अयं प्रश्नः वर्तते। उपेयुष इति पातनम् इडर्थं चेत् अजादौ इटः अतिप्रसंगः भवति। एतस्य समाधानम् अत्र अग्रे वदति वार्तिककारः। एकादिष्टस्य इयभावार्थं तु एकादिष्टस्य इगभावार्थं तु निपातनं क्रियते। तो अत्र एकादेशस्य इयभावार्थं अर्थात् इयम् इत्यादेशार्थम् अत्र निपातनं क्रियते। एकादिष्टस्य इय इति एतद् रूपं निपात्यते। तदा उच्यते ननु चोक्तं न अत्र एकादेशः प्राप्नोति। किं कारणं? दीर्घ इति दीर्घत्वेन बाध्यते। अत्र भवान् एकत्र कथयति यत्र अत्र एकादेशः प्राप्नोति। किं कारणं? दीर्घः इणः किति इति दीर्घत्वेन बाध्यते। तेन एतद् उपेयुष निपातनम् इडर्थं कृते इति भवता पूर्वम् उक्तम्। तर्हि कथम् अत्र बाधः स्यात्? दीर्घणेति दीर्घत्वेन बाध्यते। मुझे तद्धि न सुष्ठु उच्यते अर्थात् तत्स्य सूत्रस्य या वृत्तिः वर्तते सा तर्कसंगता नास्ति। तद्धि न सुष्ठु उच्यते न हि दीर्घत्वम् एकादेशं बाधते। दीर्घत्वम् एकादेशं न बाधते। तर्हि कः तर्हि बाधते? यणादेशः बाधते। स चापि क्व बाधते? यत्र अस्य निमित्तम् अस्ति। यत्र एतस्य तत्र बाध्यते। यत्र हि निमित्तं नास्ति निष्प्रतिद्वन्द्वः तत्र एकादेशः न कश्चित्
दोषः तत्र आपतति इत्थम् अत्र समाहितवान् भाष्यकारः। कैयटोपि अत्र किञ्चित् वदति। सः कथयति यत् एवं तत्र क्षम्यतां, तत्र पूर्वं भाष्यं यद् वर्तते तद् भाष्यम् अग्रे विधाय अग्रे तत्र कैयट ग्रन्थाः पठनीयाः अस्माभिः। अग्रे भाष्यं वर्तते तद्धि न सुष्ठु उच्यते नहि दीर्घत्वम् एकादेशं बाधते। दीर्घत्वम् एकादेशं में कत्सरी बाधते, यणादेशः बाधते। स चापि को बाधते यत्र अस्य निमित्तम् अस्ति। यत्र निमित्तं यणः नास्ति तत्र न बाध्यते। यत्र हि निमित्तं नास्ति निष्प्रतिद्वन्द्वः तत्र एकादेशः वर्तते। तत्र एकादेश विधान कश्चन दोषः। अत्र कस्तर्हि इति प्रतीकमादाय अत्र कैयटः कथयति इणो यण् इत्यनेन अजादौ विधीयमानः इत्यर्थः। ननु चोक्तम् ईयतु हि इत्यत्र अभ्यास दीर्घत्वे कृते एकादेशात् पूर्वं वर्णादाङ्गं बलीयः इति यणि कृते स्थानिवत्वात् एकादेशः प्राप्नोति च अवश्यम् अभ्यास दीर्घत्वेन एकादेशः बाध्यः इति सूच्यते। किन्तु तत्र तस्मिन् विषये तत्र एवं वक्तुं शक्यते यत्र अस्य निमित्तम् अस्ति यणादेशः स चापि को बाधते। कस्मिन् अस्ति बाधते? यत्र अस्य निमित्तम् अस्ति तत्रैव बाधते। यत्र निमित्तं नास्ति तत्र न बाधते। यत्र हि निमित्तं नास्ति निष्प्रतिद्वन्द्वः तत्र एकादेशः। तत्र एकादेशः विधानं यद् वर्तते तत् अत्र न भवितुं तथा अर्हति। अतएव अत्र उच्यते यत्र अस्य निमित्तम् अस्ति तत्र कार्यं करणीयं। यत्र हि निमित्तं नास्ति नित्य प्रतिद्वन्द्वः तत्र एकादेशः भवति इति कथयति। अत्र एका शङ्का अपि कैयटः करोति। ननु चोक्तम् ईयतु हि इत्यत्र अभ्यास दीर्घत्वे कृते एकादेशात् पूर्वं वारणादाङ्गं बलीय इति यणि कृते स्थानिवत्वात् एकादेशः प्राप्नोति। स्थानिवत्वात् एकादेशः भवितुम् अर्हति। किन्तु अत्र किमस्ति? अत्र अभ्यास ततश्च अवश्यम् अभ्यास दीर्घत्वेन एकादेशः वाच्यः इति वक्तुं शक्यते। तदा नैष दोषः। नहि स्थानिद्भावेन रूपम् अतिदिश्यते। स्थानं केवलं धर्मः अतिदिश्यते न तु रूपम् अतिदिश्यते। अतः तादृशः प्रयोगः न भवितुमर्हति। रूपाश्रयश्च पूर्वपरयोः का देशो न यकारस्य भवितुमर्हति। अथवा यणादेशेन वारणादाङ्गम् इति वचने बाधितस्य एकादेशस्य पुनः स्थानिद्वात् बाधित्वेन प्रवृत्त्यभावात् बाधिते पुनः प्रवृत्तिर्न भवति इत्यर्थः। इत्थम् अत्र अयं विचारः अत्र समागतः। अग्रे तत्र वार्तिककारः वार्तिकं प्रस्तौति। व्यञ्जने यणादेशार्थं वा अथवा व्यञ्जन एव यणादेशः निपात्यते यणादेशे कृते एकाच् इति ईट् सिद्धो भवति। नारायण व्यञ्जने अथवा व्यञ्जन एव यणादेशः व्यञ्जनः एव यणादेशः निपात्यते तत्र यणादेशे कृते एकाच् इति इट् सिद्धः भवति। यतो हि एकाच् भवति एकाच्त्वा तत्र भास्वेकाचात् घसाम् इत्यनेन अनेकाच्त्वात् तत्र तथा न भवति। एवम् अत्र प्रतिपादितम्। अथवा व्यञ्जन एव यणादेशः निपात्यते यणादेशे कृते एकाच् इति इट् सिद्धो भवति। अपर आह नोपेयवान् निपात्यः दुर्वाचनात् दृढ भविष्यति परत्वात्। उपेयवान् इत्येव निपातनं क्रियताम्। तत्र अग्रे वार्तिकं वर्तते। नोपेयवान् निपात्यः दुर्वचनात् इट् भविष्यति परत्वात् इत्युक्तं। परत्वात् क्रियताम् इति परत्वात् दुर्वचनं क्रियताम् इट् इति निर्वचनं कृताम् इति कृताम्। परत्वात् अत्र इट् भविष्यति। निर्वचनस्य प्राप्तिः वर्तते इडागमस्य प्राप्तिः वर्तते। परत्वात् इडागमः भविष्यति विप्रतिषेधेन। यतो हि इडो भाषायां केवल भूतमात्रे वा लिट् विधेयस्य तस्य च नित्यं क्वसु आदेशः भवति कार्यान्तरं तु सिद्ध्यत्येव इत्यर्थः इति कैयटः अत्र तस्य तात्पर्यं प्रतिपादयति। अग्रे उच्यते इहापि तर्हि दुर्वचनात् इट् स्यात् विविधवान् चिच्छिद्वान् इति। अत्रापि यथा विविधधातोः
कषु प्रत्यय द्वित्वाधिकारे कृते सति विभेदवान् इति भवति। छिद् धातोः स्वादिवृत्ते कृते सति चिद्वार भवति। इत्थम् अत्र विचारः सञ्जातः। अग्रे तावत् वार्तिककारः अपर आहित्यति तत्र अन्यस्य मतं प्रस्तौति भाष्यकारः वार्तिककारश्च नोपेयिवान् निपात्य द्विर्वचनात् इड् भविष्यति परत्वात्। द्विर्वचनं क्रियताम् इट् इति परत्वात् इड् भविष्यति प्रतिषेधे। एवं इहापि तर्हि द्विर्वचनात् दिट् स्यात् विविद्वान् चिच्छिद्वान्। अत्र कोशुपत्रः भवति द्विर्वचनवादिकं भवति। अन्येषाम् एकाचां द्विर्वचनं नित्यम् इत्यः। अन्येषाम् एकाचां द्विर्वचनं नित्यं भवति। अन्येषाम् एकाचां द्विर्वचनं नित्यं भवति। कृतेपि प्राप्नोति अकृते नारायण। अग्रे तत्र वार्तिकमस्ति। अस्य पुनः इट् च नित्यो द्विर्वचनं च न विहन्यते। अस्य पुनः इट् चैवं नित्यः एवं नित्यः वर्तते। अस्य हि द्विर्वचनं च न विहन्यते। अस्य द्विर्वचनाधिकार्यं न भवति। अर्थात् अस्य इटः निमित्तं द्विर्वचनेन न विहन्यते इत्यर्थः। द्विर्वचने चैकत्वात्। द्विर्वचने सत् तत्र एकाच्त्वं भवति। द्विर्वचने कृते एकादेशे एकाच् भवति। तस्मात् इड् बाधते द्वित्वम्। तस्मात् इड् आगमः पूर्वं द्वित्वं बाधते, अतः पूर्वम् इड् आगमः भवति, अनन्तरं द्वित्वाधिकार्यं सरति। अनुचानः कर्तरि। अनुचानः कर्तरि वक्तव्यः। अर्थात् कर्तरि अर्थे अत्र अनुचानः इत्यत्र कोषु प्रत्ययः भवति। अग्रे तत्रोच्यते यत् दुर्वचने चैकास्त्वात् इत्युक्ते दुर्वचने कृते एकादेशे एकाच् भवति। दुर्वचन तस्माद् इड् बाधते द्रुवम्। एवं तस्मात् इड् बाधते द्वित्वं। तस्मात् इट् द्विर्वचनं बाधते। अनुचानः कर्तरि। अनुचानः कर्तरि इति वक्तव्यम्। अर्थात् कर्तरि तस्य रूपं जायते। अनुक्तवान् अनुचानः। अनुचानः अनुक्तवान्। अनुक्तम् इत्येव अर्थः तस्य भवति। इत्थम् अत्र एतस्य व्याख्यानं वर्तते। नोपेयिवान् निपात्यः द्विर्वचनात् इड् भविष्यति परत्वात्। अर्थात् उपेयिवान् द्विर्वचन न निपात्यः द्विर्वचनात् इड् भविष्यति परत्वात्। अन्येषामपि अन्येषाम् एकाचां द्विर्वचनम् एवं अत्र विहितम्। अग्रे किं भवति अत्र अस्य पुनः इट् च नित्यः द्विर्वचनं न विहन्यते। अस्य च पुनः इडागमः नित्यः वर्तते, किन्तु दुर्वचनस्य विहननं न भवति। दुर्वचने चैकस्त्वात् तस्मात् इड् बाधते द्वित्वम्। इत्थम् अत्र एतत् सूत्रस्य व्याख्यानं भगवता भाष्यकारेण अत्र विहितम्। इत्थम् अत्र विचारः सञ्जातः। अग्रे तावत् सूत्रमस्ति लुङ् इति। वर्तते किं लुङ् लकारस्य विषये चिन्तनम्। अत्र एकस्मिन् विषये ध्यानं देयमस्ति। यत्र यः पुनः अत्र इड् भवति तो अस्य पुनः इट् च नित्यः द्विवचनं च न विहन्यते। द्विवचने च एकास्त्वात् तस्मात् इड् बाधते इति द्वित्वं भवति। इत्थम् अत्र काशिकाकारेण समाधानं तत्र विहितम्। अग्रे तत्र लुङ् लकारः भवति। लुङ् इति सूत्रं वर्तते। भूते इत्यस्य अनुवृत्तिरायाति, तो हि भूते इति अधिकारसूत्रमस्ति, अतः भूते लुङ् इति सूत्रार्थः निष्पद्यते। तथैव अत्र काशिकाग्रन्थेऽपि व्याख्यातं वर्तते। भूते इत्येव वर्तते। भूतेयं वर्तमानात् धातोः लुङ् प्रत्ययो भवति। अकारशीत् आहारशीत् इति रूपाणि अत्र दत्तानि सन्ति। एवं वस धातोः लुङ् रात्रिविशेषे जागरणसन्ततौ वक्तव्यः। जागरणसन्ततौ रात्रिविशेषे वस धातोः अत्र लुङ् भवति इति अयं सूचितवान्। क्व भवान् उषितः अहमत्र अवासम् इति प्रयोगोऽपि अत्र व्याख्यातो भवति। इत्थम् अत्र विचारः भाष्यकारेण अत्र प्रस्तुतः काशिकाकारेण।
भाष्ये तावत् एतस्मिन् सूत्रे की विचार तावत् विचार्यते लुङ् लुङ् लिटोः अपवाद प्रसंगः भूत भविष्यतोः अविशेषवचनः। अत्र लुङ् लिटोः अपवादः प्राप्नोति। लुङ् इत्यस्य लिटः इत्यस्य अपवादः अत्र प्राप्नोति। अगमाम घोषान् अगमाम घोषाम् इत्यत्र गमधातोः लङ् नकारः वर्तते। एवमेव अत्र अगमाम घोषान् अपाम पयः आशयिष्महि पूतिक तृणेषु गमिष्याम घोषान् पश्यामः पयः शयिष्यामहो। एवं अत्र उच्यते लुङ् लिटोरवाद प्रसंगा भूत भविष्यतोः अविशेष वचनात्। अर्थात लुङ् लिटः अपवादः अत्र प्राप्नोति। लुङ् लिटः अपवादः कः वर्तते? अत्र लिट् लकारः वर्तते। अगमाम घोषान् अत्र लङ् लकारः भवति, तत्र अबाधत्वात् अगमाम घोषान् इति। एवमेव अपां पयः अशयिष्मै पूतिकृणेषु गमिष्यामः घोषान् पश्यामः पशून्। एवं अग्रे तत्र एतस्य प्रयोगं लुङ् लकारस्य प्रयोगं प्रस्तौति भाष्यकारः। अगमाम् इत्यपि प्रयोगः लुङ् लकारस्य, अपाम् इति प्रयोगः अशयिष्महि पूतिकृणेतेषु। अत्र लृङ् लकारस्य प्रयोगः वर्तते। गमिष्यामः घोषान् पश्यामः लिट् लकारस्य। एवं अत्र विचारः भवति। भाष्यकारः अत्र कथयति अशयिष्महि पूतिकतृणेषु गमिष्यामः घोषान् पास्यामः पयः शयिष्यामः पूतिकृणेषु। किं कारणं? भूतभविष्यतोः वर्तमानोः तत्र भूतभविष्यतोः अविशेषवचनात् इति उक्तं वर्तते। भूतभविष्यतोः अविशेष सामान्यवचनात् भूतभविष्यतोः अविशेषेण एतो विधीयते। अविशेषं सामान्येन कौ च तौ लुङ् लिटौ इति प्रत्ययो तयोर्विशेषविहितौ लुङ् पटौ अपवादौ प्राप्नुतः। अत्र विशेषतः एतस्मिन् विषये यादृशः विचारः वर्तते तद्विषये एव वयं विचारं कुर्मः। तयोः विशेषविहितौ लङ् लिटौ अपवादौ प्राप्नुतः। तयोः लुङ् लिटोः तयोः विशेषविहितौ लुङ् लिटौ अपवादो। लगः अपवादः लङ् इति, लुङः अपवादः लङ् इति। एवमेव तयोर् इत्यत्र लक्ष्मी एवं अत्र अस्ति यत् तयोर्विशेषविहितौ लङ् लिटौ अपवादौ प्राप्तः। अत्र लुङ् लिटोः अपवादः अत्र लङ् लुटौ इति भवतः इति एवम् अस्ति। अग्रे तावत् उच्यते नवा अपवादस्य निमित्ताभावात् अनद्यतने हि तयोर्विधानम्। एवं नास्ति अर्थात् अपवादस्य निमित्ताभावात् अपवादशास्त्रस्य निमित्तं नास्ति। अपवादशास्त्रस्य निमित्ताभावात् अत्र अनद्यतने तयोः विधानम् अर्थात् तत्र लङ् लुटोः विधानं भवति इति विचारः जायते। न वा एष दोषः किं कारणम्? अपवादस्य निमित्तं अपवाद निमित्तं नास्ति, न अत्र अपवादस्य निमित्तम् अस्ति। किं कारणम्? अनद्यतने तयोः विधानम् अनद्यतने हि तौ लङ् लुटौ इति विधीयेते। लङ् लकारस्य भूते लुट् लकारस्य भविष्यति रूपं भवति। न च अत्र अद्यतनकालः विवक्षितः किं तर्हि भूतकालसामान्यं भविष्यत्कालसामान्यं च विवक्षितं वर्तते। अतः तयोर्विषयेऽपि तत्र कोसु प्रत्ययः भवति, लुङ् लकारः भवति। यद्यपि तावत् शक्यते वक्तुं गमिष्यामः घोषान् पास्यामः पयः शयिष्यामहे पूतिकृणेतुषि, किन्तु अत्र यत्र एतन् न ज्ञायते किं करोति इदं च कथं
एवं अत्र उच्यते यत् एतस्मिन् विषये यत् अवादस्य निमित्ताभाव नत्र अवादस्य निमित्तं किं कारणादि और विधानादि हि तौ लोंग लिटौ विधीयते न च अत्र दत्नकारा विवक्षिता किं तर्हि भूतकाल सामान्य भविष्यत्काल सामान्यं च इति भाष्यकारः समाहितवान्। अग्रे कश्चन आक्षेपः भाष्यकारः क्षिपति यद्यपि तावत् एतत् शक्यते वक्तुं गमिष्यामः घोषान् पास्यामः पयः इति तु प्रयोग सामान्यर्भवति शैष्यामहे पूतीकृणेतेषु किन्तु यत्र एतन्न ज्ञायते किं कदेति कथं तु अगमाम घोषान् अपाम पयः कया रीत्या सा तथा भव अशहिष्महि पूतीकृणेतेषु पूतीकतृणेषु यत्र एतन्निर्ज्ञातं न भवति अमुष्मिन् अहानिगतम् इति तावत् तत्र तथा ज्ञानं स्यात्। समाधानम् एतस्य भाष्यकारः हे प्रस्तौति अत्रापि न वा अपवादस्य निमित्ताभावात् आराध्यतने हि तयोर्विधानमित्येव। अत्र न वा अर्थात् यद् भवतः प्रतिपादितं तत् शोभनं नास्ति अवादस्य निमित्ताभावात् अवादस्य अत्र किमपि निमित्तं नास्ति तो निमित्ताभावात् अनद्यतने हि तयोर्विधानम् अर्थात् लङ्लकारस्यापि अनद्यतने विधानं भवति अथ च लिट् लकारस्यापि अनद्यतने विधानं भवति तयोर्विधानमित्येव। कथं पुनः सतोः नामाविवक्षा स्यात् इति कथनस्य किं तात्पर्यं तदा उच्यते सतः अपि अविवक्षा भवति पुनः विद्यमानस्यापि अविवक्षा तत्र वक्तुं शक्यते तद्यथा अलोमिका एडका अनुदरा कन्या अत्र लोमाः अपि वर्तन्ते उदरोऽपि वर्तते तथापि अनुदरा कन्या लोटः तत्र नास्ति तो एवं रूपेण अत्र एतस्य विचारः सञ्जातः सतोऽपि अविवक्षा भवति उच्यते अत्र कारणं वर्तते अत्र एवं उच्यते यत् विद्यमानस्य अविवक्षा न भवति सतः अपि अविवक्षा भवति इति कथने उच्यते तद् यथा अलोमिका एडिका एडका अर्थात् या तत्र मेषा भवति सलोमिका वर्तते तथापि तत्र अलोमिका अल्परोमः अल्पार्थे अत्र न वर्तते अनुदरा कन्या अत्र उदरं त्वस्य किन्तु अल्पोदरा वर्तते सा कन्या अनुदरा कन्या वर्तते असतश्च विवक्षा भवति अविद्यमानस्यापि विवक्षा भवति तद्यथा समुद्रः कुण्डिका विन्ध्यो वर्धितकम् एवं रूपेण अत्रापि दोषः न भवति तद् रूपतया तस्य प्रयोगस्य सत्त्वात्। अग्रे तत्र भाष्यकारः कथयति वसेर् लुङ् रात्रिशेषे वस धातोः लुङ् लकारः भवति रात्रिशेषे विशेष रात्रिशेषे अर्थात् प्रातः काले अर्थात् एतद् भवति तदा भवति यथा तन्याये प्रत्युत्थाने प्रत्युथं कञ्चित् पृच्छति क्व भवान् उषितः अत्र प्रत्युत्थाने प्रातः काले जागरणे समये तत्र कश्चन प्रश्न भवान् तत्र रात्रौ क्व भवान् उषितः स अत्र अमुत्र आवासम् अत्रैव मम वासः आसीत् तो अमुत्र आवासम् इति अमुत्र आवासम् इति प्राप्नोति तत्र लुङि सति अत्र अमुत्र अवात्सम् इति भवति इति विषये कथनमस्ति। जागरण संततौ इति वक्तव्यं यो हि मुहूर्तमात्रमपि शोभति तत्र अमुत्र आवासम् इत्येव भवितव्यं मुहूर्तमात्रमपि शोभति तदापि भवति रात्रिपर्यन्तं शोभति तदापि भवति तो एवं जागरण संतति विषये सर्वत्र तस्य अयं नियमः जायते तस्य परिपालनं तत्र भवति तथा व्यवहार विषये अतएव एतादृशं व्याख्यानम् एतस्य सूत्रस्य अनद्यत लुङ् इत्यस्य भगवता भाष्यकारेण विहितं स इदो समयः सञ्जातः अतः अत्रैव विरम्यते सर्वेभ्यो नमः। जयतु संस्कृतं जयतु भारत।